ॐ शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदाम् जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकाम् विदधति पद्मासने संस्थिताम् वन्देताम् परमेश्वरीम् भगवतीम् बुद्धिप्रदां शारदाम् रविरुद्रपितामहविष्णुनुतम् हरिचन्दनकुम्कुमपङ्कयुतम् मुनिवृन्दगणेन्द्रसमानयुतम् तव नौमि सरस्वतिपादयुगम् शशिशुद्धसुधाहिमधामयुतम् शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतम् तव नौमि सरस्वतिपादयुगम् कनकाब्जविभूषितभूतिभवम् भवभावविभासितभिन्नपदम् प्रभुचित्तसमाहित साधुपदम् तव नौमि सरस्वतिपादयुगम् भवसागरमज्जनभीतिनुतम् प्रतिपादितसन्ततिकारमिदम् विमलादिकशुद्धविशुद्धपदम् तव नौमि सरस्वतिपादयुगम् मतिहीनजनाश्रयपादमिदम् सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभावम् तव नौमि
सारस्वतीपादयुगम् परिपूर्ण मनोरथ धामनिधिम् परमार्थ विचार विवेक विधिम् सुरायोषित सेवित पादतलम् तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्युतिशुभ्रकरम् विषयादि महाभयवर्णहरम् निजकान्ति विलेपित चन्द्रशिवम् तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थिति भीतिपदम् गुणगौरवगर्वित सत्यपदम् कमलोदर कोमल पादतलम् तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम्।